व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य गोष्पदं सेविता सेवित प्रमाणेषु विष्किरः शकनौ वा आश्चर्यमनित्ये मस्कर मस्करिणौ वेणु परिव्राजकयोः पारस्कर प्रभृतीनि च संज्ञायाम् एतेषु सूत्रेषु विचारः प्रवर्तते। पूर्वं सूत्रं वर्तते गोष्पदं सेविता सेवित प्रमाणेषु। एतद्विषये तावत् काशिकाकारः वदति यत् गोष्पदम् इति सुट् निपात्यते, अर्थात् निपातनार्थम् एतत् सूत्रम् अत्र कृतं वर्तते। तत्र कीदृशं निपातनं? गोः परस्य पद शब्दस्य सुडागमः भवतु एवं रूपेण सुडागमः निपात्यते। तस्य च षत्वं भवति। कुत्र षत्वं भवति? कस्मिन् विषये षत्वं भवति? सेविते सेविते प्रमाणे च विषये, सेवित विषये असेवित विषये प्रमाण विषये च। यथा अत्र प्रयोगः वर्तते गोष्पदो देशः। गोष्पदो देशः इत्यत्र अनेन सूत्रेणैव अत्र सुडागमः भवति। गावः पद्यन्ते अस्मिन्। गोष्पदम् इत्यस्य, गोष्पदो देशः इत्यस्य विग्रहः गावः पद्यन्ते अस्मिन् इति सूत्रेण अत्र गोः पूर्वक पदधातोः घ प्रत्ययः भवति पुंस संज्ञायां घ प्रायण इति सूत्रेण। तेन गोष्पदः देशः इति भवति। अत्र कर्तरि षष्ठी भवति। एवं रूपेण अत्र स्वरूपम् एतस्य वर्तते। गावः पद्यन्ते यस्मिन् देशे सः। कथं भूतः सः? गोभिः सेवितः देशः गोष्पदः। गोभिः सेवितः देशः गोष्पदः उच्यते। अत्र अतएव अत्र सेविते इत्यर्थे अत्र षत्वं भवति, सुडागमश्च। असेवित विषये वर्तते। यथा अगोस्पदानि अरण्यानि, विग्रहस्तथैव अत्रापि। असेविते गोष्पद शब्दः न संभवति। अगोष्पद शब्दार्थं निपातनम्। किं तात्पर्यम् एतस्य? तावत् काशिका ग्रंथस्य असेविते गोष्पद शब्दः न संभवति। अर्थात असेवित अर्थे गोष्पद इति शब्दः सामान्यैः सूत्रैः न सिद्धः भवितुमर्हति। अस्मात् हेतोः अत्र निपातनात् एतत् कार्यं कृतं वर्तते। इति अगोष्पद शब्दार्थं निपातनं, शब्दार्थस्यापि निपातनं भवति। यद्देवं नार्थः एतेन,
अत्र प्रश्नः अपि भवति यद्येवम् एवं स्थितिः वर्तते नार्थः एतेन अर्थात् अगोष्पति शब्दस्य प्रयोगार्थस्य का आवश्यकता वर्तते यदा तस्य स्थितिरेव नास्ति तदा उच्यते गोष्पद प्रतिषेधात् अगोष्पदं भविष्यति यदा गोष्पदस्य प्रतिषेधः नायं देशः गोष्पदः न गोष्पदः इति अगोष्पदः एवं रूपेण तथा दर्शनार्थं तथा भवितुमर्हति इति एतस्य तात्पर्यं वर्तते गोष्पद प्रतिषेधात् अगोष्पदं भविष्यति इति कस्यचित् प्रश्नः तद्विषये उत्तरति ग्रन्थकारः सत्यमेतत् भवता कथनं सत्यमस्ति यत्र तु सेवित प्रसंगः अस्ति तत्रैव गोष्पदम् यत्र सेवित प्रसंगः वर्तते तत्र गोष्पदम् इति यत्र तु अत्यन्त असंभव एव यत्र गोष्पदत्वं संभवं कथमपि नास्ति तत्र न स्यात् तत्र तादृशः प्रयोगः न भवेत् इति कृत्वा अगोष्पदान्यरण्यानि इति भवति कथं भवति सूत्रे असेवित ग्रहणात् तत्रापि भवति चेत् अत्र असेवित इति कथनं सूत्रे न स्यात् सेविता सेवित प्रमाणेषु इत्युक्तं वर्तते सूत्रे तस्माद्धेतोः असेवित ग्रहण सामर्थ्यात् अगोष्पदानि अरण्यानि इत्यत्रापि भवति अर्थात् एवं भूतानि अरण्यानि अन्यत्र गावः चरितुं न शक्नुवन्ति इति तात्पर्यं वर्तते यानि हि महान्ति आरण्यानि येषु गवाम् अत्यन्त असंभवः एवं भूतानि महान्ति अरण्यानि यत्र गवाम् स्थितिः संभवा नास्ति अनेके हिंसकाः जीवाः वर्तन्ते तेषां भक्षणं करिष्यन्ति अनेके दोषाः अपि वर्तन्ते तथा भूतं तत्र तृणं नास्ति यत्र तेषां तासां वा उदरपूर्तिः भवितुमर्हेत् इति कृत्वा तत्कथनं वर्तते अतः तान्येव तानि एवम् उच्यन्ते एवं रूपेण अर्थात् असेवित ग्रहण सामर्थ्यादेव अगौष्पदानि अरण्यानि इत्यत्र षत्वं सुडागमश्च भवतः इति तात्पर्यम् एवं तत्र सेवित विषये असेवित विषये अधुना प्रमाण विषये गोष्पदमात्रं क्षेत्रम् क्षेत्रमेतं तादृशं वर्तते गोष्पदम् अत्यल्पम् इति कृत्वा तथा भूतम् अत्र प्रमाण विषये एवं न भवितुमर्हति गोष्पदमात्रमेव क्षेत्रम् किन्तु तत्र उपचारात् तथा कथनं वर्तते गोष्पदपूरं वृष्टो देवः अत्र तथा भवितुमर्हति गोष्पदमात्रं क्षेत्रं कस्यचित् क्षेत्रम् अतीव लघु वर्तते तद्विषये गोष्पदमात्रं क्षेत्रम् इति उपचारात् कथनं वर्तते किन्तु गोष्पदपूरं वृष्टो देवः इति तु प्रमाणं भवितुमर्हति कथमिति तथा वृष्टिः दृश्यते यदा अल्पा वृष्टिः भवति तदा गोष्पदपूरं वृष्टो देव इति वक्तुं शक्यते नात्र गोष्पदं स्वार्थप्रतिपादनार्थम् उपादीयते किं तर्हि क्षेत्रस्य वृष्टेश्च परिच्छेत्तुम् इयत्ताम् अत्र गोष्पद शब्दः स्वार्थं प्रतिपादयितुं नोच्यते नोपादीयते किमर्थम् उपादीयते क्षेत्रस्य वृष्टेश्च परिच्छेत्तुम् तस्य प्रमाणार्थम् एतावदेव क्षेत्रम् एतावतैव वृष्टि एवं रूपेण तथा कथनार्थम् प्रश्नः भवति सेवित प्रमाणेषु इति किमर्थम् एतानि दत्तानि तदा उच्यते एतेभ्यः भिन्नेषु अर्थेषु सुडागमः षत्वं च न भवेत् इति एतदर्थं वर्तते गोः पदं गोपदम् एवं रूपेण तत्र वर्तते षष्ठी तत्पुरुष समासः तो इत्थं काशिकाकारेण एतस्य सम्यक् विचारं कृतवान् अधुना वयं
भाष्यदृष्ट्या विचारयामः। भाष्यकारः किम् अत्र कथयति? भाष्यकारः कथयति इदम् अति बहु क्रियते सेविते असेविते प्रमाणे इति। एतेषां बहूनां ग्रहणं किमर्थं वर्तते इति मन्ये तादृशविषये अत्र एवं भूतः प्रश्नः भवितुमर्हति। सेवितप्रमाणयोरित्येव सिद्धम्। सेवितप्रमाण केवलम् अत्र द्वयोरेव ग्रहणं भवतु, नाम असेवित इत्यस्य ग्रहणं मास्तु। सेविते असेविते सेविते असेविते प्रमाणे इति बहु वर्तते। केवलं सेवितप्रमाणयोः इत्येव सिद्धम्, इत्येव तत्र स्वरूपं भवतु नाम। अत्र सेवित ग्रहणस्य असेवित ग्रहणस्य आवश्यकता नास्ति। प्रश्नः भवति तर्हि केन इदानीम् असेविते भविष्यति? असेविते विषये तत्र अगोष्पदानि अरण्यानि इत्येवं भूतानि उदाहरणानि कथं सिद्धानि स्युः इति प्रश्नः जागर्ति। केन इदानीम् असेविते भविष्यति इति भाष्यग्रन्थः। तत्र भाष्यकारः तद्विषये कथयति नया सेवित प्रतिषेधं विज्ञास्यामः। तत्र नय समासं वयं करिष्यामः। तो नया सेवित प्रतिषेधं विज्ञास्यामः, न सेवितः असेवितः इति रूपेण। तत्र असेवित इति रूपेण अपि तस्य ग्रहणं स्यात्। तदा उच्यते नैवं शक्यम्। अत्र एवं नास्ति, यतोहि अत्र सेवित इत्युक्ते भवतः कथनम् एवं वर्तते यत्र सेवित इत्यस्य न सेवितः असेवितः इत्युच्यते चेत् तर्हि उत्तरपदप्रधानस्य अत्र सेवितस्य प्राधान्यं स्यात्। तेन असेवित विषयेपि अत्र षत्वं सुडागमश्च भवितुमर्हति इति भवतः आशयः। न शोभनं, नैवं शक्यम्। सेवित प्रसंगे एव यथा स्यात् असेविते न स्यात्। तत्र सेवित इति ग्रहणात् सेवित प्रसंगे एव सुडागमः षत्वं च भवेताम्, असेविते इति न भवेताम् भवेत्। एतदर्थम् अत्र असेवित इत्यापि ग्रहणं कृतं वर्तते। असेवित ग्रहणे पुनः क्रियमाणे बहुव्रीहिः अयं विज्ञायते। अत्र बहुव्रीहि समासः अत्र विज्ञास्यते। अविद्यमान सेविते इति असेविते, अविद्यमान सेविते इति असेविते। तात्पर्यं किमस्ति? अत्र बहुव्रीहि समासः। अविद्यमानं सेवितं यस्मिन् तत् असेविते अविद्यमान सेविते एवं रूपेण तात्पर्यं जायते। तस्मात् असेवित ग्रहणं कर्तव्यम्। एतदर्थम् अत्र असेवित ग्रहणं करणीयम् इति अत्र एवं भूतः विचारः जातः। अत्र कश्चन विचारः वर्तते प्रदीपकारस्य, सोऽपि अवलोकनीयः। अत्र सेवित प्रसंगे इति विषये कैयटः कथयति यत्र सेवनं संभवति तत्रैव स्यात्, यत्र तु गवाम् अत्यन्तम् असंभवः तत्र न स्यात् सेवित ग्रहणेन इति। सेवित प्रसंगे एव स्यात् इत्यस्य तात्पर्यं वर्तते। तेन यत्र गवाम् अत्यन्त असेवित ग्रहणे सामर्थ्यात् तु बहुव्रीहि आश्रियते। असेवित ग्रहणं यदा भवति तदा तत्र अविद्यमानं सेवितं यस्मिन् सः असेवितः अथवा तत् असेवितम् एव रूपेण। अरण्य विषये असेवितं, यतानि अरण्यानि असेवितानि एवं रूपेण तत्र भवितुमर्हति। तेन यत्र गवाम् अत्यन्तम् असंभवः, गवाम् अत्यन्तम् असंभवः न भवितुमर्हन्ति गावः तत्र कदाचिदपि। तत्र अगोष्पद शब्दः प्रयोक्तव्यः, न तु सेवित प्रसंगे इति केचन कथयन्ति। तद्विषये अन्ये तु इत्यादिना प्रतिपादयति कैयटः।
अविशेषेण अगोष्पद शब्द प्रयोगमिच्छन्ति। अविशेषेण अगोष्पद शब्दम इच्छन्ति केचन। असेविते गोष्पद शब्दस्य असंभवात् अगोष्पद शब्दार्थम असेवित ग्रहणम। असेविते गोष्पद इति शब्दस्य प्रयोगस्य असंभवात् अगोष्पद शब्दार्थम अर्थात अगोष्पद शब्दस्य साधुत्व विधानार्थम अत्र असेवित ग्रहणम सूत्रे कृतं वर्तते। इह प्रमाणे गोष्पद शब्दः निपात्यते। यदा वर्षादेः परिच्छेदः प्रतिपाद्यते गोष्पद पूरं वृष्टो देवः गोष्पद मात्रं क्षेत्रम् इत्यत्र। यथा अस्माभिः पूर्वम् उक्तम् आसीत्, क्षेत्र विषये यथार्थतः प्रमाणत्वं न सिद्ध्यति। अतएव अत्र तत्र कैयटोऽपि कथयति नात्र गोष्पदं स्वार्थम् उपादीयते। गोष्पदमात्रं क्षेत्रम् इत्यत्र गोष्पदं स्वार्थं नोपादीयते। यथा चेलक्नोपम वृष्टो देवः अत्र असत्यपि चेलक्नोपे प्रयुज्यते तथात्र गोष्पदं पूरं वृष्टो देव इत्यत्रापि तथा अत्र वर्तते। तो एवं एतस्य व्याख्यानम् अत्र कैयटेन विहितम्। अत्र यत् कथनं वर्तते कैयटस्य यत् अविशेषेण गोष्पद शब्द प्रयोगमिच्छन्ति तद्विषये नागेशः कथयति अरण्यादौ ग्रामादौ च इत्यर्थः। तत्र अन्ये तु इत्यादिना यत् कथनं वर्तते तत् कैयटस्य कस्यचित् अन्यस्य वा इत्यापि आशंका भवति। यतोहि अत्र केचित् पदेन भिन्नं मतम् उक्तवान् कैयटः, अन्ये तु इत्यादिना भिन्नम्। अत्र नागेशः कथयति प्रथमः यः सिद्धान्तः केचित् इत्यादिना स तु कैयटस्य वर्तते, किन्तु द्वितीयः यः अन्येतु इति कथनं वर्तते तत् अन्येतु इति कथनेन कैयटः तत्र स्वीयाम् अरुचिं सूचयति। प्रतिवादे तथा अत्र नागेशः अत्रापि बीजं तु बहुव्रीहि समासमात्र प्रदर्शक भाष्य विरोधः। केवलं बहुव्रीहि समासमात्रस्य प्रदर्शनं यद् भाष्य विरोधः तत्र विरोधः वर्तते। किंच गोष्पद शब्देनैव नय समास बहुव्रीहिभ्यां सिद्धे असेवित ग्रहण सार्थक्यम दुरुपादम इत्याह। अर्थात नय समास बहुव्रीहिभ्यां सिद्धे सेवित ग्रहण सार्थक्यम दुरुपपादम इति तत्र अरुचि बीजस्य स्वरूपं वर्तते। इत्थम् अत्र भाष्य ग्रंथे कैयट ग्रंथे उद्योत ग्रंथे च अत्र विचारः संजातः। अग्रे सूत्रं वर्तते अत्र विष्किरः शकुनौ वा। अत्र एकः विचारः अत्र करणीयः वर्तते। भाष्यकारः भाष्यग्रन्थे विष्किरः शकुनिर्विकिरो वा इति सूत्रं पूर्वं व्याख्याति, अनन्तरम् आश्चर्यमनित्ये इति सूत्रं व्याख्याति। यद्यपि अष्टाध्याय्याम् आश्चर्यमनित्येति सूत्रं पूर्वं वर्तते, तत्र सूत्रक्रमः एवम् अस्ति। अत्र गोष्पदं सेविता सेवित प्रमाणेषु आस्पदं प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्के वस्करः अपस्करो रथांगम विष्किरः शकुनिर्विकिरो वा। तो पश्यन्तु तावत् तत्र आश्चर्यमनित्येति सूत्रं पूर्वम् आगतम्, अनन्तरं विष्किरः शकुनिर्विकिरो वा इति सूत्रं वर्तते। किन्तु भाष्यकारः विष्किरः शकुनिर्विकिरो वा इति सूत्रं पूर्वं व्याख्याति, अनन्तरम् आश्चर्यमनित्येति सूत्रं व्याख्याति।
भाष्ये तावत् आस्पदं प्रतिष्ठायां वर्चेवस्करः अपस्करो रथांगम एतेषु सूत्रेषु भाष्यग्रन्थः नास्ति इति बोध्यम्। विष्किरः शकुनिर्विकिरो वा इति सूत्रविषये अत्र काशिकाकारः कथयति विकिर इति कीर्तेः विपूर्वस्य इगुपधज्ञा प्रीकरः कः इति क प्रत्यये विहिते शुट् निपात्यते। शकुनिश्चेत् भवति विकिर शब्दाभिधेयो वा शकुनिर्भवति। सर्वे शकुनयः भक्ष्याः विष्किराः कुक्कुटादृते। किं तात्पर्यम् एतस्य ग्रन्थस्य? सामान्य रूपेण विपूर्वक क्री धातोः अत्र इगुपधज्ञा प्रीकिरः किरः कः इति सूत्रेण क प्रत्यये सति विकिरः इति रूपं भवति। किन्तु अत्र अनेन सूत्रेण किं विधीयते? अत्र विपूर्वकात् क्री धातोः यदा क प्रत्यये सति विकिरः इति रूपं जायते तदा अनेन सूत्रेण शुट् निपात्यते, विकल्पेन शुट् निपात्यते। तेन विष्किरः इति रूपं भवति, विकिरः इति रूपं भवति। विष्किरः शकुनिर्वा विकिरो वा इत्येव रूपेण उक्तं वर्तते। चेत् विकिर इति शब्देन पक्षिणां ग्रहणं भवति चेत् तदा अत्र विष्किरः इति प्रयोगः। शकुनिश्चेत् भवति विष्किरः इति एवं। विकिर शब्दाभिधेयो वा शकुनिर्भवति। सर्वे अत्र शकुनयः विकिर शब्दाभिधेयाः भवन्ति। अतएव अत्र प्रयोगः अत्र दत्तः वर्तते। सर्वे शकुनयो भक्ष्या विष्किराः कुक्कुटादृते। कुक्कुटं विहाय सर्वे पक्षिणः भक्ष्याः विष्किराः एवं रूपेण उक्तं वर्तते। अत्र विष्किरो वा शकुनौ इति वा ग्रहणेन शुड् विकल्पे सिद्धे विकिर ग्रहणम् इह तस्यापि शकुनेः अन्यत्र प्रयोगो मा भूत्। अर्थात विष्किरः शकुनिः विष्किरः शकुनिर्वा एवं रूपेण सूत्रं स्यात्। विकिरः इति यत् ग्रहणं वर्तते तस्य तात्पर्यं किमस्ति? किमर्थम् अत्र विकिरः? यतो एवं भवति सूत्रेषु केवलं विधेयस्वरूपं दर्श्यते, न तु विधेयाभावस्वरूपं दर्श्यते। यथा अत्र षुडागम विधानार्थं निपातनात् अत्र विष्किरः इति प्रयोगः दत्तः। तो विष्किरः शकुनिर्वा इत्येव रूपं स्यात्। विकिरः इति पृथक्तया ग्रहणं वर्तते, तस्य किं तात्पर्यं वर्तते? षुडागमस्तु वैकल्पिकः, एकदा भवति एकदा न भवति। यदा भवति तदा विष्किरः इति प्रयोगः, यदा न भवति तदा विकिरः इति प्रयोगः स्वयमेव स्यात्। तत्र एतस्य ग्रहणं यद् वर्तते तस्यापि शकुनेः अन्यत्र प्रयोगः न भवेत् एतदर्थम्। अर्थात् विष्किरः इत्यस्यापि शकुनि विषये प्रयोगः भवतु, सुडागमा भावपक्षेपि विकिरः यः शब्दः तस्यापि प्रयोगः शकुनि विषये भवतु, अन्यत्र न भवेत्। एतदर्थं विकिरः विष्किरः इति प्रयोगद्वयम् अत्र सूत्रे उपात्तम्। एवं रूपेण अत्र व्याख्यातवान् तत्र काशिकाकारः। अधुना वयं भाष्य दृष्ट्या विचारयामः। भाष्यकारः कथयति विष्किरः शकुनौ विकिरो वा। अत्र वस्तुतः यः सूत्रग्रन्थः अस्माभिः व्याख्यातः तत्र काशिका दृष्ट्या, तत्र काशिका ग्रन्थे सूत्रस्य तादृशं स्वरूपमेव वर्तते। जय श्री राम। शकुनिर्विकिरो वा एवं रूपेण।
अत्र भाष्यकार एतस्य सूत्रस्य स्वरूपं यद्दर्शितं तद् विशिरः शकुनौ वा इत्येव वर्तते। यदा वयं पश्यामः अष्टाध्यायी ग्रन्थं तत्र कीदृशं स्वरूपं सूत्रस्य वर्तते इत्यपि जय श्री राम। तत्र सूत्रकारः अत्र विशिरः शकुनौ वा इत्येव सूत्रं सूत्रितवान्। तेन यः ग्रन्थः वर्तते काशिकाकारस्य सः शोभनः अशोभनः प्रमाणिका वा अप्रमाणिको वा इत्येव विचारः अस्माभिः करणीयः। वस्तुतः यः ग्रन्थः सूत्रग्रन्थः काशिकावृत्तौ वर्तते सः कात्यायनवार्तिकमाश्रित्य वर्तते। यतो हि कात्यायनः तथा कथयति विष्किरः शकुनौ विकिरो वा। विष्करः इति शब्दस्य प्रयोगः शकुनौ भवति, विकिरो वा इत्यस्यापि प्रयोगः भवति। विष्किरः शकुनौ विकिरो वेति वक्तव्यम्। शकुनौ वा इत्युच्यमाने शकुनौ वा स्यात् अन्यत्रापि नित्यम्। अर्थात शकुनौ अपि शकुनौ एव विष्किरः इति शब्दस्य प्रयोगः भवति, विकिरः इति शब्दस्य प्रयोगः भवति। तो शकुनौ वा स्यात् अत्रापि स्यात् इति तात्पर्यम्। नित्यं स्यात् अत्रापि नित्यं स्यात्। एतद्विषये कैयटः कथयति विष्किरः शकुनौ वा इति सूत्रपाठम् आश्रित्य वार्तिकारम्भः शकुनौ वा स्यात् इति सिद्धस्य शब्दस्य विकल्पेन अभिसम्बन्धः नास्ति। ये सिद्ध शब्द से विकल्पेन अभिसम्बन्धः नास्ति। यथा मेध्या पशुर्विभाषित इति नात्र पशुत्वं विकल्प्यते किन्तर्हि आलम्बनं विकल्प्यते। ततश्च अधिकरण विकल्पः प्राप्नोति इति भावः। यदि तर्हि अन्यत्रापि स्यात्। किमर्थं शकुनिग्रहणम्? एतद्विषये उच्यते यत्तुल्यजातीय प्रतिपत्त्यर्थं स्यात्। यत्तुल्यजातीय प्रतिपत्त्यर्थं स्यात् अर्थात तुल्यजातीयस्य परिज्ञानार्थं तद्वर्तते इत्यस्य किं तात्पर्यम्? अर्थात शकुनौ वा भवति तत्तुल्यजातीये अन्यस्मिन् अपि भवति इत्यर्थः। इति तात्पर्यम्। प्रश्नः भवति तत्तर्हि वक्तव्यम् पृथक्तया तस्य कथनं करणीयं वा? उच्यते न वक्तव्यम्। नहि वा वचनेन शकुनिः अभिसंबध्यते। अत्र वा इत्यस्य शकुनि शब्देन संबंधः नास्ति। तर्हि केन संबंधः वर्तते? वा शब्दस्य। तदा उच्यते न वा वचनेन शकुनिः अभिसंबध्यते किन्तर्हि निपातनम् अभिसंबध्यते। निपातनं यद् भवति तत् संबध्यते। अर्थात विकल्पेन निपातनं भवति सुडागमस्य। तेन विष्किरः इत्येतत् निपातनं शकुनौ वा निपात्यते। अर्थात निपातनं विकल्पेन भवति। सुटः भावः अत्र न विकल्पते इत्यर्थः। एवं निपातन शब्देन कर्म व्युत्पत्त्या अत्र सुट उच्यते। निपातनद्वारा सुडागमः सुट प्राप्तः विधीयते तस्यैव विकल्पेन अर्थात सुडागमस्य विकल्पः भवति इत्यर्थः। यतो हि निपातनं सुडागमस्यैव भवति। अतः अत्रापि तादृशी स्थितिः एवम् अत्र उक्तं वर्तते। इत्थम् एतस्य सूत्रस्य विचारः अत्र प्रवर्तितः। अधुना वयं विचारयामः आश्चर्यमनित्ये इति सूत्रम्। यथा अस्माभिः पूर्वम् उक्तम् आसीत् आश्चर्यमनित्ये इति सूत्रम् विष्किरः शकुनिर्विकारो वा इत्यस्मात् प्राक् वर्तते। अष्टाध्यायी ग्रन्थे काशिका ग्रन्थे च।
किन्तु भाष्यग्रन्थे पश्चात् वर्तते, तत्र मन्ये कश्चन विचारः भाष्यग्रन्थे भवेत्। भाष्यग्रन्थे विचारण परम्परायां तद्विषये वयं विचारयामः। अधुना काशिकादृष्ट्या विचारः भवति, अनित्यतया विषयभूतया अद्भुतत्वम् इह लक्ष्यते, तस्मिन् आश्चर्यं निपात्यते। आङ् पूर्वक चर धातुः वर्तते, चरे राङि चागुरौ इति सूत्रेण अत्र यत् प्रत्ययः भवति, न आश्चर्यः इति भवति। अगुरौ आचर्यो देशः इति भवति। आचर्यो देशः इति विषय तत्र षुडागमे सति आश्चर्यो देशः इति भवितुमर्हति। अतएव अत्र अनित्यतया विषयभूतया जय श्री राम। अद्भुतत्वम् इह लक्ष्यते। आश्चर्यं न अद्भुतत्वम्। अद्भुतत्वस्य अत्र अर्थस्य अत्र यदा प्राप्तिः भवति तस्मिन् आश्चर्यं निपात्यते। अत्र काशिकाकारः वदति, चरे राङि चागुरौ इति यत् प्रत्यये कृते निपातना सुडागमः आश्चर्यं यदि स भुञ्जीत। एवं भूता कश्चित् जनः न कुत्रापि भुङ्क्ते। तदा कश्चन कहते अस्माकं गृहे सः आचार्यः भोक्तुम् आयाति। तदा स कथयति आश्चर्यं यदि स भुञ्जीत। एवं रूपेण अत्र आश्चर्यम् अत्र प्रयोगः वर्तते। आश्चर्यं यदि सो अधीत सोधीत। तो अत्र आश्चर्य शब्दस्य अद्भुतत्व विषये अत्र चित्रम् अद्भुतम् इत्यर्थः। चित्रं विचित्रं चित्रम् आश्चर्यम्। आश्चर्य शब्दस्य अद्भुतार्थे चित्रार्थे तत्र दुस्संभव विषय असंभव विषय वा असंभवस्य संभवनं दृष्ट्वा तथा भवति कश्चन। अनित्य इति किम्? आश्चर्यं कर्म शोभनम्। अनित्य विषय अत्र आश्चर्यं कर्म शोभनम्। अनित्य इति किम्? आश्चर्यं कर्म शोभनम् अत्र उक्तं वर्तते। आश्चर्यं कर्म शोभनं न अनुष्ठेयम्। अनुष्ठानार्थे अत्र नित्यार्थे नास्ति। तदापि अत्र कार्यं वर्तते, सुडागमः भवति। अत्र एवं क्षम्यताम्, अत्र आचर्यम् अनुष्ठेयम्। आचर्यं कर्मशोभनम् इति अत्र विपरीतपाठः वर्तते मन्ये। अत्र त्रुटिः अस्ति। अतएव अनित्ये इति किम्? आचर्यं कर्मशोभनम् इति वक्तव्यम्। अत्र त्रुटिः अस्ति। षुडागमः अत्र न भवति इत्यर्थः। अतएव तादृशम् अत्र उत्तरं दत्तं वर्तते। अतः अत्र यः ग्रन्थः सः दूषितः वर्तते टङ्कणकार्येण। अस्तु तावत्। एवं भूतः विचारः अत्र समागतः काशिकाग्रन्थे। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्य कीदृशः विचारः वर्तते। भाष्यकारः कथयति आश्चर्यम् अद्भुते। अद्भुते अर्थे आश्चर्य शब्दस्य निपातनं भवति। आश्चर्यम् अद्भुते इति वक्तव्यम्। इहापि यथा स्यात् आश्चर्यमुच्चता वृक्षस्य, आश्चर्यं नीलाद्यौः, आश्चर्यम् अन्तरिक्षे अबन्धनानि नक्षत्राणि न पतन्ति। एतत् सर्वम् आश्चर्यम्। तो आश्चर्य विषय अद्भुत विषये अत्र आश्चर्यम् इति निपातनं भवति। तो एवं सूत्रं मन्ये करणीयम्। आश्चर्यमनित्यम् अद्भुते इति धिया आश्चर्यम् अद्भुते इति कथनं वर्तते कात्यायनस्य। तद्विषये भाष्यकारः विचारयति। अत्र अद्भुते इति वक्तव्यं वा न वा वक्तव्यम्। अतएव प्रश्नः भवति तत्तर्हि वक्तव्यं प्रतिपादिति भाष्यकारः न वक्तव्यम्। अनित्ये इत्येव सिद्धम्। अनित्ये इत्येव सिद्धं भवति। यः तावत् आश्चर्यम् उच्चता वृक्षस्य इति आश्चर्यग्रहणेन न वृक्षः अभिसम्बध्यते। आश्चर्यग्रहणेन अत्र वृक्षः न अभिसम्बध्यते। किं तर्हि उच्चता सम्बध्यते अभिसम्बध्यते। सा च अनित्या। एवं उच्चता वृक्षोऽस्य नैव दृश्यते, अतः सा अनित्या, नित्या नास्ति। यः सर्वदा भवति सा नित्या।
यदा यत्र क्वचित् भवति तर्हि सा अनित्या भवति। अतएव अत्र अनित्या वर्तते। आश्चर्यं नीलाद्यौः नाश्चर्यग्रहणेन द्यौरपि सम्पद्यते, किं तर्हि नीलता सम्पद्यते, सा च नीलता अनित्या वर्तते। आश्चर्यम् अंतरिक्षे अबन्धनानि नक्षत्राणि न पतन्ति। अत्र आश्चर्यग्रहणे नक्षत्राणि न अभिसम्बध्यन्ते। तर्हि किं सम्बध्यन्ते? पतनक्रिया, पतनक्रिया सम्बध्यते। सा च पतनक्रिया अनित्या, कदाचित् भवति कदाचित् न भवति। किं तर्हि पतनक्रिया सा च अनित्या, तत्र अनित्ये इत्येव सिद्धम्। अनित्ये इत्यनेन तस्य सिद्धिर्भवितुमर्हति। अत्र अनित्यम् इत्यस्य किं तात्पर्यम्? अनित्यम् अर्थात अनियतम्। नित्यं न अनित्यं नाम अनियतम्। नियतं नास्ति, एतद् भवत्येव, कदाचित् कुत्रापि एवं रूपेण तथा दृश्यते इति कृत्वा तत्र उक्तमस्ति। अत्र अतएव अत्र उच्यता आश्चर्यं नीलादेव नाश्चर्यं ग्रहणे देव। किं तर्हि नीलता सा च नित्या। आश्चर्यम् अंतरिक्षे बन्धनानि नक्षत्राणि न पतन्ति, नाश्चर्य ग्रहणे नक्षत्राणि विसम्बध्यन्ते। किं तर्हि पतनक्रिया सा च अनित्या वर्तते। तत्र अनित्ये इत्येव सिद्धं भवितुमर्हति। अतिरिक्ततया अद्भुत इत्यस्य स्वरूपं नाङ्गीकरणीयं। यतो हि यदा नित्यं कदाचित् दृश्यते तर्हि तत् स्वयमेव अद्भुतं भवति। अर्थात अद्भुतार्थता अनित्य पदेनापि गम्या वर्तते इति कृत्वा अद्भुतार्थ प्रतीतये अत्र अद्भुत ग्रहणं न करणीयम् इति भाष्यग्रन्थस्य आशयः। तथैव कैयटादयः अपि प्रतिपादितवन्तः। अग्रे तावत् सूत्रं वर्तते मस्करमस्ककारिणौ वेणुपरिव्राजकयोः। एतत् सूत्रं वर्तते। एतत् सूत्र विषये काशिकाकारः वदति मस्कर मस्करिन् इत्येतौ यथासंख्यं निपात्येते। तत्र वेणु विषये मस्कर शब्दः निपात्यते, अर्थात् अत्र सुडागमः निपात्यते। परिव्राजक विषये मस्करिन् इति शब्दः निपात्यते। अत्र वस्तुतः मकर शब्दः अव्युत्पन्नं प्रातिपदिकं वर्तते। मकर इति शब्दः अव्युत्पन्नं तत्र कश्चन एवं भूतः धातुः प्रत्ययो न वर्तते येन तत्सादृशम् एतस्य स्वरूपं भवितुमर्हति। मकर शब्दः हि अव्युत्पन्नं प्रातिपदिकं तस्य वेणौ अभिधेयसु निपात्यते। यदा मकर इति शब्देन वेणोः अभिधानं भवति तदा सुडागमः भवति। तेन सुडागमे सति मस्कर इति रूपं भवति। अतएव अत्र उक्तं वेणुपरिव्राजकायोः इति वक्तव्यम्। वेणुपरिव्राजकायोः मस्कर इति शब्दः, मस्करिन् इति शब्दः भवति। तो द्वौ शब्दौ द्वौ अर्थौ। तेन अत्र यथासंख्यं स्यात्। अर्थात् मस्कर इति निपातनं वेणु विषये, मस्करिण इति निपातनं परिव्राजक विषये। अतएव अत्र काशिकाकारः कथयति मस्कर मस्करिन् इत्येतौ यथासंख्यं वेणु परिव्राजके च निपात्येते। मकर शब्दः हि अद्व्युत्पन्नं प्रातिपदिकं तस्य वेणोः अभिधेयसु निपात्यते। परिव्राजके त्विनिः, परिव्राजके इनि प्रत्ययः भवति। मस्करो वेणुः मस्करी परिव्राजकः। मस्करी अत्र अतिष्ठनो इत्यनेन ठन् प्रत्ययः। तो एवं रूपेण एतस्य विचारः अत्र प्रवर्तितः। अग्रे तावत् विचारः भवति वेणुपरिव्राजकयोः इति किं? मकरो ग्राहः मकरी समुद्रः। अत्र न भवति वेणुपरिव्राजक भिन्नार्थे प्रयोगस्य सत्त्वात्। केचित् पुनः अत्र माङ् उपपदे करोति, माङ्गुते करोते करणे अच प्रत्ययमपि निपातयन्ति। माङ्गश्च ह्रस्वत्वं सुट् च। केचन जनाः विद्वांसः माङ् उपपदे क्री धातोः अत्र अच प्रत्ययः, तेन अत्र करणे अर्थे अच प्रत्यये
न प्रत्ययं निपातयन् तेन मकर इति शब्दः भवति। माङ्गश्च ह्रस्वत्वं सुट् किं कार्यं भवति निपातात्? माङ्गः ह्रस्वत्वं भवति, क्री धातुः सुडागमश्च भवति, तेन मस्कर इति शब्दः निपात्यते। अन्यत्रापि भवति मस्करी, मस्करो दण्ड इति, मस्करो दण्ड इत्यपि तत्र प्रयोगः भवति। तो मा क्रियते येन प्रतिषिध्यते सा मस्करो वेणुः इति वेणु शब्दस्य निपातन विषये। मा क्रियते प्रतिषिध्यते वेणुः सः मस्करो वेणुः। वेणुग्रहणं च प्रदर्शनार्थमत्र वर्तते। जय श्री राम। अत्र अन्यत्रापि भवति मस्करो दण्डः इति प्रयोगः भवति। परिव्राजकेऽपि माङ् उत्पदे करोते ताच्छील्ये इनिः प्रत्ययः निपात्यते। माङ्गः ह्रस्वत्वं सुट् च भवति, तेन मस्करी मस्करिणौ इति भवति। तो एवं अग्रे तत्र उच्यते मा करणशीलः मस्करी कर्मापवादित्वात् परिव्राजकः उच्यते। तो मा करणशीलः मस्करी कर्मापवादत्वात् कर्मापवादित्वात् कर्मणः अवादिः भवति, तस्मात् अत्र तस्य पूर्वं प्रवृत्तिः भवति। तेन अत्र मस्करी कर्मापवादत्वात् परिव्राजकः इत्युच्यते, तस्य अर्थः परिव्राजकः भवति। सहि एव मा कुरुत कर्माणि एव रूपेण शान्ति पर्वणः श्रेयसी इति रूपं तत्र दत्तं वर्तते। इत्थं काशिका ग्रन्थे एतस्य सूत्रस्य व्याख्यानम् आयातम्। भाष्यकारः अत्र अधिकं न विचारयति, सामान्य रूपेण कथयति मस्करी ग्रहणं शक्य कर्तुम्। अत्र मस्करी इति ग्रहणस्य आवश्यकता नास्ति। कथं मस्करी परिव्राजक इति रूपं कथं स्यात्? इनैतन् मत्वर्थीयेन, अत्र मत्वर्थीयेन इन प्रत्ययेन सिद्धिः स्यात्। मस्करः अस्ति इति अस् इति मस्करी न वै मस्करी मस्करः अस्य अस्ति इति परिव्राजकः। तर्हि किं स्यात्? मा कृत कर्माणि मा कृतः कर्माणि इति शान्तिः वः श्रेयसी। अतः अत्र म इति शब्दात् परस्य क्री धातोः सुडागमः सति अत्र मस्कर इति शब्दः हिनि सति मस्करी इति शब्दः भवति। एवं एतत् सूत्रस्य व्याख्यानम् अत्र भाष्यकारेण विहितम्। अग्रे सूत्रं वर्तते पारस्कर प्रभृतीनि च संज्ञायाम्। एतस्य सूत्रस्य विषये तावत् काशिकाकारः भवति कथयति नैमित्तिकानि तानि मुक्षोः अपि कर्तव्यानि। अर्थात पारस्कर प्रभृतीनि च शब्दस्वरूपाणि निपात्यन्ते संज्ञायाम्। पारस्कर गणपठितानि यानि पदानि तानि शब्दस्वरूपाणि निपात्यन्ते। कुत्र संज्ञा निपात्यन्ते? यथा पारस्करो देशः, कारस्करो वृक्षः, एवं रथस्पा नदी, किष्कुः प्रमाणं किष्किन्ध्या गुहा। तो एवं रूपेण एते प्रयोगाः तत्र दत्ताः सन्ति। तद्बृहतो करपत्योश्चोरदेवतयोः सुड्तलोपश्च इति वार्तिकम्। तरपत्यो अर्थात तर शब्दे परे, देवतावाची शब्दे परे किं भवति? अत्र चोर शब्दस्य देवता शब्दस्य सुडागमः भवति, तलोपश्च भवति। तेन तस्करः चौरः बृहस्पतिर्देवता। तत् शब्दात् तत्र सुडागमः भवति।
अथ च अत्र करपत्योः चोरदेवतयोः षुडागमः भवति तलोपश्च इति वार्तिकस्य रूपम्। तेन तस्करः चोरः बृहस्पतिर्देवता भवति। चोरदेवतयोरिति किम्? चोरार्थे देवतार्थे कथम् उक्तं? तो तत्करः बृहस्पतिः बृहत्पतिः। अत्र तथा स्वरूपं नास्ति, अतः अत्र तत्करः तद्बृहस्पतिः रूपं स्यात्। अग्रे तावत् उच्यते संज्ञाग्रहणात् उपाधि परिग्रहे सिद्धे गणे चोर देवता ग्रहणम प्रपंचार्थम। अर्थात संज्ञाग्रहणात् उपाधि परिग्रहे सिद्धे अत्र गणे चोर देवता ग्रहणम किमर्थम? प्रपंचार्थम। प्रपंचार्थम नाम स्पष्टतया प्रतिपादनार्थम, येन सम्यक्तया एतेषां शब्दानां साधु शब्दानां बोधः स्यात्। प्रातुं पतौ गविकर्तरि इति वार्तिकं वर्तते। तूत्पत्तौ धातौ प्रशब्दात् परः सुट् भवति गविकर्तरि एतस्य भवति। यथा प्रस्तुम्पति गौः इति। अत्र गवीति किं? गवीति शब्दः कथम् आगतः? तो प्रतुम्पति वनस्पतिः अत्र कार्यकरणार्थं जय श्री राम अत्र दत्तं वर्तते। पारस्कर प्रभृतिः अत्र आकृतिगणः भवति। केचन शब्दाः तत्र वर्तन्ते, केचन न वर्तन्ते। अभीतलक्षणाशुड् पारस्कर प्रभृतिषु द्रष्टव्यः। प्रायश्चित्तं प्रायश्चित्ती यदुक्तं प्रामाण्यचित्तयोः षोडस्कारो वा इति तत्संगृहीतं स्यात्। एवं रूपेण एतस्य विषये स्वीयं व्याख्यानं प्रस्तुतवान्। अत्र काशिकाकारः एतद्विषये भाष्यकारः अतिसंक्षेपतया एव वदति। सः कथयति पारस्कर प्रभृतीनि च अविहितलक्षणः सुट् पारस्कर प्रभृतिषु द्रष्टव्यः। अविहितलक्षणं यस्य विधानं न वर्तते, तथापि यत्र निपातना तत्र भवति। पारस्कारि प्रभृतिषु पारस्करो देशः, कारस्करो वृक्षः, रथस्पा नदी, किष्किन्ध्या गुहा, किष्कुः, अत्र सर्वे प्रयोगाः अत्र दत्ताः सन्ति। तद्बृहतो करपत्योश्चोरदेवतो सुहृत् षुट्तलोपश्च। तत् शब्दस्यात् बृहत् शब्दाच्च कर शब्दे परे पति शब्दे परे। तो चोरार्थे देवतार्थे च तत्र सुडागमस्य लोपः भवति। अग्रे तावत् उच्यते अत्र कर शब्दे परे पति शब्दे परे यः सुडागमः भवति तत्र चौरार्थे देवतार्थे एव। तेन तस्करः बृहस्पति इति भवति। प्रायस्य चित्तयोः सुडस्कारो वा, अथवा अत्र प्राय शब्दात् चिति चित्त शब्दे वा परे अत्र षुड्कारः भवति, सुडःकारः भवति। यथा अत्र प्रायश्चित्तिः। एवं अग्रे अत्र अन्यत्र सुडागमः तथा न दृश्यते। एवं रीत्या अत्र करशब्दे एवं करशब्दे पतिशब्दे अत्र सुडागमः भवति। एवं प्रायः इत्यस्य चिति चित्त शब्दे च परे सुडागमः भवति। एतत् कथितम्। एवं रूपेण अत्र भाष्यदृशा अपि एतत् सूत्रस्य व्याख्यानं जातम्। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।